ஓம் ஸ்ரீ குருப்யோ நமஹ. ஓம் ஸ்ரீ மகாபெரியவா போற்றி. தெய்வீக ஒலி அன்பர்கள் அனைவருக்கும் எனது நமஸ்காரங்கள். அன்பர்களே, இன்று 2026 மார்ச் 3ஆம் தேதி சந்திர கிரகணம் ஆகும். இந்த சந்திர கிரகணம் மாலை 3:20 ஆரம்பித்து மாலை 5:04 5:20 உச்சத்தை அடைந்து மாலை 6:46 6:47 மணி அளவிற்குள் மோட்சத்தை அடைகிறது. இந்த சந்திர கிரகண காலமானது மிகவும் முக்கியமானதாகும். மாலை 3:20 6:46 வரையிலான இந்த காலத்தில் நாம் முக்கியமான மந்திர ஜபங்களை கேட்பது நமக்கும் நம் குடும்பத்திற்கும் நீங்கள் கனவிலும் கூட எதிர்பார்க்காத உச்சமான பலன்களை கொடுக்கும். இந்த சந்திர கிரகணத்தின் போது ருத்ராம்சமான ஸ்ரீமத் ஹனுமானின் கவச்சத்தை கேட்பது மிக மிகச் சிறந்ததாகும். இன்று நாம் கேட்கப் போகும் இந்த பஞ்சமுக ஹனுமான் கவச மந்திரத்தை நீங்கள் ஒரு முறை கேட்டால் போதும், 1 கோடி முறை கேட்டதற்கான பலனை கொடுக்கக்கூடிய கிரகண புண்ணிய காலமாகும் இது. அன்பர்களே, இந்த வாய்ப்பை கண்டிப்பாக தவறவிடாதீர்கள். நீங்கள் கேட்கும் அனைத்து செல்வங்களையும் அளிக்கும் புண்ணிய கிரகண காலம் இது. மேலும் தாமதிக்காமல் அந்த புண்ணிய மகா மந்திரங்களை நாம் கேட்கலாம் வாருங்கள். ஹரிஹி ஓம். ஸ்ரீ பஞ்சமுக ஹனுமத் கவசம். அஸ்ய ஸ்ரீ பஞ்சமுக ஹனுமன் மந்திரஸ்ய பிரம்மா ரிஷிஹி காயத்ரீ சந்தஹ பஞ்சமுக விராட் ஹனுமான் தேவதா ஹ்ரீம் பீஜம் ஸ்ரீம் சக்திஹி க்ரௌம் கீலகம் க்ரூம் கவசம் க்ரைம் அஸ்த்ராய ஃபட் இதி திக்பந்தஹ. ஸ்ரீ கருட உவாச அத த்யானம் பிரவக்ஷ்யாமி ஸ்ருணு சர்வாங்க சுந்தரி யத்கிருதம் தேவதேவேன த்யானம் ஹனுமதః பிரியம் பஞ்சவக்த்ரம் மகாபீமம் த்ரிபஞ்ச நயனைர்யுதம் பாஹுபிர்தசபிர்யுக்தம் சர்வகாமார்த்த சித்திதம். பூர்வம் து வானரம் வக்த்ரம் கோடி சூரிய சமப்பிரபம் தம்ஷ்ட்ராகராளவதனம் ப்ருகுடி குட்டிலேக்ஷணம். அஸ்யைவ தக்ஷிணம் வக்த்ரம் நாரசிம்ஹம் மகாத்புதம் அத்யுக்ரதேஜோ வபுஷம் பீஷணம் பயநாசனம். பశ్చిமம் காருடம் வக்த்ரம் வக்ரதுண்டம் மகாபலம் சர்வநாக பிரசமனம் விஷபூதாதிகிருந்தனம். உத்தரம் சௌகரம் வக்த்ரம் கிருஷ்ணம் தீப்தம் நபோபமம் பாதாள சிம்ஹ வேதாள ஜ்வரரோகாதிகிருந்தனம். ஊர்த்வம் ஹயானனம் கோரம் தானவாந்தகரம் பரம் ஏன வக்த்ரேண விப்ரேந்திர தாரகாख्यं மகாசுரம். ஜகான சரணம் தத் ஸ்யாத் சர்வசத்ருஹரம் பரம் த்யாத்வா பஞ்சமுகம் ருத்ரம் ஹனுமந்தம் தயாநிதிம். खड्गं त्रिशूलं खड्वाङ्गं पाशमङ्कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं भिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम्। प्रेतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखम्। पञ्चास्यमच्युतमनेकविचित्रवर्ण वक्त्रं शशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुकुटैरुपशोभिताङ्गं पिङ्काक्षमाद्यमनिशं मनसा स्मरामि। मर्कटेशं महोत्साहं सर्वशत्रुहरं परं शत्रुं संहर मां रक्ष श्रीमन्नापदमुद्धर। हरिमर्कटमर्कटमन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलता। ॐ हरिमर्कटाय स्वाहा। ஓம் நமோ பகவதே பஞ்சவதனாய பூர்வகபிமுகாய சகலசத்ரு சம்ஹாரகாய ஸ்வாஹா. ஓம் நமோ பகவதே பஞ்சவதனாய தக்ஷிணமுகாய கராலவதனாய நரசிம்ஹாய சகலபூத பிரமதனாய ஸ்வாஹா. ஓம் நமோ பகவதே பஞ்சவதனாய பశ్చిమముఖాయ கருடானனாய சகல விஷஹராய ஸ்வாஹா. ஓம் நமோ பகவதே பஞ்சவதனாய உத்தரமுகாய ஆதிவராகாய சகல சம்பத்கராய ஸ்வாஹா. ஓம் நமோ பகவதே பஞ்சவதனாய ஊர்த்வமுகாய ஹயக்ரீவாய சகல ஜனவசங்கராய ஸ்வாஹா. ஓம் அஸ்ய ஸ்ரீ பஞ்சமுக ஹனுமன் மந்திரஸ்ய ஸ்ரீ ராமச்சந்திர ரிஷிः அனுஷ்டுப் ಛಂದಃ பஞ்சமுக வீர ஹனுமான் தேவதா. ஹனுமான் இதி பீஜம், வாயுபுத்திர இதி சக்திः, அஞ்சனீசுத இதி கீலகம். ஸ்ரீராமதூத ஹனுமத் பிரசாத சித்தியர்த்தே ஜபே விநியோகः இதி ரிஷ்யாதிகம் வின்யசேத். அத கரந்யாசः. ஓம் அஞ்சனீசுதாய அங்குஷ்டாभ्यां நமः. ஓம் ருத்ரமூர்த்தயே தர்ஜனீभ्यां நமः. ஓம் வாயுபுத்ராய மத்தியமாभ्यां நமः. ஓம் அக்னிகர்ப்பாய அநாமிகாभ्यां நமः. ஓம் ராமதூதாய கனிஷ்டிகாभ्यां நமः. ஓம் பஞ்சமுக ஹனுமதே கரதலகரபிருஷ்டாभ्यां நமः. அத அங்கந்யாசः. ஓம் அஞ்சனீசுதாய ஹிருதயாய நமः. ஓம் ருத்ரமூர்த்தயே சிரசே ஸ்வாஹா. ஓம் வாயுபுத்ராய சிகாயை வஷட். ஓம் அக்னிகர்ப்பாய கவச்சாய ஹும். ஓம் ராமதூதாய நேத்ரத்ரயாய வௌஷட். ஓம் பஞ்சமுக ஹனுமதே அஸ்திராய ஃபட். பஞ்சமுக ஹனுமதே ஸ்வாஹா இதி திக்பந்தः. அத த்யானம். வந்தே வானர நாரசிம்ஹ ககராட் क्रोडाश्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा. हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाङ्कुशाद्रिं हलं खड्वाङ्गं फणिभूरुहं दशभुजं सर्वारिवीरापहम्. अथ मन्त्रः. ॐ श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलपराक्रमाय सीतादुःखनिवारणाय लङ्कादहनकारणाय महाबलप्रचण्डाय फाल्गुणसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रनिर्लङ्घनाय पिङ्गळनयनाय अमितविक्रमाय सूर्यबिम्बफलसेवनाय दुष्टिनिवारणाय दृष्टिनिरालङ्कृताय सञ्जीविनी सञ्जीविताङ्गद लक्ष्मणमहाकपिसैन्यप्राणदाय दशकण्ठविध्वंसनाय रामेष्टाय महापाल्गुणसखाय सीतासहितरामवरप्रदाय षट्प्रयोगागमपञ्चमुखवीर हनुमन्मन्त्रजपे विनियोगः. ॐ हरिमर्कटमर्कटाय बं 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 वौषट् स्वाहा. ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा. ॐ हरिमर्कटमर्कटाय खें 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 मारणाय स्वाहा. ॐ हरिमर्कटमर्कटाय लुं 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 आकर्षितसकलसम्पत्कराय स्वाहा. ॐ हरिमर्कटमर्कटाय धन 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 शत्रुस्तम्भनाय स्वाहा. ॐ ठन् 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 कूर्ममूर्तये पञ्चमुखवीर हनुमते परयन्त्र परतन्त्रोच्चाटनाय स्वाहा. ॐ कं खं गं घं ङं चं छं जं झं ञं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं शं सं हं लं क्षं स्वाहा. इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पञ्चमुख हनुमते ठन् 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 सकलशत्रुसंहरणाय स्वाहा। ॐ दक्षिणमुखाय पञ्चमुख हनुमते करालवदनाय नरसिंहाय ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः सकलभूतप्रेत दमनाय स्वाहा। ॐ पश्चिममुखाय गरुडाननाय पञ्चमुख हनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखाय आदिवराहाय लं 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 नृसिंहाय नीलकण्ठमूर्तये पञ्चमुख हनुमते स्वाहा। ॐ ऊर्ध्वमुखाय हयग्रीवाय रुं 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 रुद्रमूर्तये सकलप्रयोजननिर्वाहकाय स्वाहा। ॐ अञ्जनीसुताय वायुपुत्राय महाबलाय सीताशोकनिवारणाय श्रीरामचन्द्रकृपापादुकाय श्री महावीर्यप्रमथनाय ब्रह्माण्डनाथाय कामदाय पञ्चमुखवीरहनुमते स्वाहा। भूतप्रेतपिशाच ब्रह्मराक्षस साकिनी डाकिन्यन्तरिक्षग्रह परयन्त्र परतन्त्रोच्चाटनाय स्वाहा। सकलप्रयोजननिर्वाहकाय पञ्चमुखवीरहनुमते श्रीरामचन्द्रवरप्रसादाय जं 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 स्वाहा। इदं कवचं पठित्वा तु महाकवचं पठेन्नरः एकवारं जपेत् स्तोत्रं सर्वशत्रुनिवारणं द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं च पठेन्नित्यं सर्वसम्पत्करं शुभं चतुर्वारं पठेन्नित्यं सर्वरोगनिवारणं पञ्चवारं पठेन्नित्यं सर्वलोकवशङ्करं षड्वारं च पठेन्नित्यं सर्वदेववशङ्करं सप्तवारं पठेन्नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठेन्नित्यम् इष्टकामार्थसिद्धिदं नववारं पठेन्नित्यं राजभोगमवाप्नुयात् दशवारं पठेन्नित्यं त्रैलोक्यज्ञानदर्शनं रुद्रावृत्तिं पठेन्नित्यं सर्वसिद्धिर्भवेद्ध्रुवम् निर्बलो रोगयुक्तश्च महाव्याध्यादिपीडितः कवचस्मरणेनैव महाबलमवाप्नुयात्। इति श्री सुदर्शन संहितायां श्री रामचंद्र सीता प्रोक्तं श्री पंचमुख हनुमत्कवचं संपूर्णम्। ஓம் ஸ்ரீ குருப்யோ நமஹ. மகா பெரியவா திருவடிகளே சரணம். தெய்வீக ஒலி எங்கும் பரவட்டும்.